सप्तमः राजोवाच दुःखादिजन्मे मनसः स्वचित्तायत्ततां विदा ज्ञानतोपयदाज्ञस्य गमेतन्मुनि सप्तमा अजन्यजगत्पुत्रेर्दारेर्वृत्तिस्ततोऽज्ञता संचिक्तस्तेजहार्दी तथाप्यतीमेतदहन्यताप्यत्यन्तदुःखितो दुष्टदोषेण विषये ममत्वा कुष्ठमानसो तद्गमेतन्महाभागजन्मोह ज्ञानिरोदपि ममास्य च भवत्येषा विवेकान्धस्य मूढता श्रीरुवाच ज्ञानमस्तसमस्तस्याजिन्दोर्विषयगोचरे विषयाश्च महाभागयान्ति चैवं पृथक् पृथको दिवान्धा प्राणके चित्रात्रावन्तास्तनापरे केचिद्दिवादधारात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानदोमनजास्तत्सिं किन्तु तेन हि केवलम् तो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां चेत्तेषां तुल्यमन्यत्तदो भयो ज्ञाने विशदपश्येतान् पतङ्गान् चावचञ्जुषो मोक्षान्तान् मोहान् पीड्यमानान् अपेक्षुधा मानुषामनजं व्याघ्रसाभिलाषास्तुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां किन्न पश्यसि तथापि मतावर्ते मोहकर्ते निपातिता माया प्रभावेन संसारस्थितिकारिणां तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पदे महमया हरेश्चैषादया सम्मोह्यते जगतो ज्ञानिनामुपजेतां श्रीदेवी भगवती हि सा अनादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगते चराचरं सैषा प्रसन्ना वरदान्द्रणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवत्कायि सा देवी महामायेति यां भवा प्रवीति कथमुत्पन्ना सा कर्मा स्याच्च किन्द्रिया नमश्चण्डिकायै ॐ ह्रीं ऋषिरुवाच ॐ देवासुरमभूद्युद्धं पूर्णमब्धिषतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे महावीरैर्देवसैन्यं पराजितं चित्वा च सकला देवानिन्द्रोऽधोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्रैत्रेष गरुडध्वजौ तन्तयोस्मत्तन्महिषासुरदेष्टितं त्यजजाकरयामातृदेवामनोविस्तरम् सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति निराकृताः सर्वे तेन देवगणाभुवि विचरन्ति यथा मध्यामखिषेणुतरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रपन्नास्मावधस्तस्य विचिन्त्यताम् शम्य देवानां वचांस्य मधुसूदनः चकारकोपं शम्भुश्च मृगुलीकुटिलानरौ ततोऽतिकोपपूर्णस्य चिक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्ते च तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयद्विषा यदभूच्छां भवन् तेजस्तेनाजायत तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा स्तरयोर्मृत्युं मध्यमैन्द्रेण च भवतु वारुणेन च जङ्घोरुर्दम्नस्तेजसा भव ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तन्ताः सम्भूतां प्राजापथ्येन तेजसा नयनत्रयज्जग्ने तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा समस्तदेवानां तेजोराशिसमुद्भवा तां विलोक्यवनं प्राप्रमरामहिषान्तिता शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः वर्णं शक्तिं ततो तस्ये हुताशनः भारतो दत्तवांश्चापं बाणपूर्णे तदेषुधि वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् ताद्यमोदण्डं पाशं चात्मपदर्तनौ प्रजापतिश्चाक्षमालां ततो ब्रह्माकमण्डलौ समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालस्य दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं भारमजरे तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा दिव्यं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् तानि समस्ताः स्वङ्गुलीषुधा विश्वकर्मा ततो तस्यै परशुं याति निर्मलम् अस्त्राण्यनेकरूपाणि तदा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरशिरसि चापराम् जलधस्तस्यै पङ्कजं चातिशोभनं हिमवात्माहनं सिंहं दत्तानि विविधानि च ददावशून्यं सुरयापानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् आगहारं ततो तस्यै धत्तेय पृथिवीमिमाम् अन्येरुपसरे देवी भूषणे राजदैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः
तस्यानादेन घोरेण कृत्सनमापूरितन्नभः महताप्रतिशब्दो महानभूतो चक्षवः सकला लोकाः समुद्राश्च गम्भीरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदास्तामोच सिंहवाहिनीम् वर्मणयश्चेनां भक्तिनं प्राप्तमूर्तयः दृष्ट्वा समस्तं संशक्तं त्रैलोक्यममनालयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थरुदायुधाः आह्किमेतदिति क्रोधादाभाष्य महिषासुरः तावतं सप्तमशेषेण सुधैर्वृतः सददर्श ततो देवी व्याप्तलोकत्रयां द्विषा अदाक्रान्त्यानतभवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जयानि स्वनेन ताम् हस्रेण समन्ताद्याप्यतं स्थिता ततप्रवर्ते युद्धं तया देव्या सुरद्विषा शस्त्रास्त्रैर्बोधामुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः चामरश्चान्येश्चितरङ्गबलान्वितः तथा नामैते सिद्धरयुग्राक्षो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाधिभिश्च निगितैरशिलोमा महासुरः वृतोर्धानां कोट्या च युद्धे तस्मिन्न युध्यता बिडालाख्ययुतानां च पञ्चाधिभिरतायुधैः युधः सञ्जिगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तुरथानां दन्तिनां तथा युधः सञ्जिगे देव्या खड्गैः परशुभट्टिशैः केचिच्च चिक्षपुष्यक्यैः केचित् पाशांस्तथा परे लीलयैव प्रजिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्ताननादेवी स्तूयमानासुरऋषिभिः चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुजेयांश्च युध्यमानारणेऽम्बिका सत्यः सम्भूता गणाशतसहस्रशः यजुधस्ते परशुभिर्बिन्दिपालाशिभट्टशैः नाशयन्तो सुरगणां देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणां शङ्खांस्तथा परे दैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास दैवान्यान् घण्टास्वनविमोहितान् विपाशेन पद्माजान्यानकर्षयतो केचिद्गुदागुदास्ते क्षे खड्गपातैस्तदा विपोथिता निपातेन गदया भविषेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः भूमो भिन्ना शूलेन वक्षसे निरन्तराशरोगेण कृता केचित्रणाजिरे येनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्छन्नाश्छन्नग्रीवास्तथा परे वेदरण्येषामन्ये मध्ये वितारिताः विच्छिन्नजङ्गास्त्वपरे केतुर्व्या महासुराः एकवाक्पक्षचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः देव्या गृहीत परमायुधाः नरदश्चाप्सरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्छन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः नागाश्वेरसदैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये जासुरसैन्यस्य वारणासुरवाजिनाम् महासैन्यमसुराणां तथाम्बिका स च सिंहो महानादमुत्सृजन् धृतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयः जगदम्बार्पणमस्तु निहन्यमानं दत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षरः कोपाद्ययौ योद्धुमथाम्बिकाम् तस्य छित्त्वा ततो देवी लेलयैव शरोत्करान् जघानतुरगान् बाणैर्गन्तारं चैव वाजिनाम् सच्छिन्नधन्वा विरधो हताश्वो हतसारथिः अभ्यतावतां देवीं खड्गचर्मधरोऽसुरः तस्याः खड्गो भुजं प्राप्य बफालनृपनन्दन ततो जग्रह शूलं सकोपादुरणलोचनः दृष्ट्वा तदापदच्छूलं देवी शूलममुञ्चता तेन दच्छत धानीतं शूलं स च महासुरः ततो
दिव्यास्तामम्बिकाधृतं हुङ्कारेण पातयामास निष्प्रभाम् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधेतेनोच्चे श्रितशारिणा ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् देवी क्रुद्धा गदापातैः सोर्णयामासजोद्धतं वाष्कलं भिन्दिपालेन बाणैस्ताम्रं दधान्धकम् बिडालस्याशिनाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा पुरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् निपात्य प्रमधानेकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रे ततोऽम्बिका एकभ्रमणभिक्षुन्नामहि तस्य व्यशीर्यता लाङ्गूलेन हतश्चाभ्यप्लावयामास सर्वतः इति क्रोधसमात्मातामापतन्तुं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तथा करोत् ततः सिंहः भवत्सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वदमानय स्वाहा स्वाहा
लक्ष्मी गणपतये इमानि नमः भूस्वाहा अग्नयाय नमः भूस्वाहा अग्नय नमः भुवस्वाहा वाजवद नमः स्वस्वाहा सूर्याय नमः ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे महादेवाय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा तत्पुरुषाय विद्महे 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 वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा भूस्वाहा अग्नये नमः भुवस्वाहा वाजवद नमः स्वस्वाहा सूर्याय नमः यजमानस्य लक्ष्मी गणपति प्रसाद सिद्धिरस्तु सर्वारिष्ट शान्तिरस्तु ओम गं गणपतये नमः स्वाहा गणपतये नमः ओम गं गणपतये नमः स्वाहा गणपति ओम गं गणपतये नमः स्वाहा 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 भूस्वाहा अग्नये नमः भुवस्वाहा वाजवद नमः स्वस्वाहा सूर्याय नमः ओम सुब्रह्मण्य मोलन చెప్పేద్దామా ओम नमो सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे दिविदेभ्यः सर्पेभ्यो नमः स्वाहा ओम नमो सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे दिविदेभ्यः सर्पेभ्यो नमः स्वाहा ओम नमो सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे दिविदेभ्यः सर्पेभ्यो नमः स्वाहा नमो सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे दिविदेभ्यः सर्पेभ्यो नमः स्वाहा ओम ऐं ह्रीं क्लीं सौः संसरवण भवाय स्वाहा स्वाहा सुब्रह्मण्याय नमः ओम भूः ओम भवः ओम स्वाहा ओम हौं ओम यों ओम स्वाहा ओम भवः ओम भूः त्र्यंबकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकं वन्दनान् मृत्योर्मुक्षीमामृतात् स्वाहा ओम भवः ओम भूः